ॐ श्रीगणेशाय नमः। अथ श्रीकनकधारास्तोत्रम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमतृपा प्रणिहितानि गतागतानि। मालाद्रसोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम्। आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीकपक्ष्मिनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनायाः। वावन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति यात्तडिदङ्गनेवा। मातुः समस्तजगतां महनीयमूर्त भद्राणि मे दशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमता किल यत् प्रभावान् माङ्गल्यभारि मधुमाथिनि मन्मथेना। मय्या पतेत्यदेहमन्थरमीक्षणार्धं मन्दालसञ्चमकरालयकन्यकायाः। दद्याद्दया नुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम्। नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टिरायाः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्ठीस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि। त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरन् सङ्कलयन्तु मान्ये। यत्कटाक्षसम्पासनाविधि सेवकस्य सकलार्थसम्पदः। सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसजिनले सरोजहस्ते धवतलराङ्कुशगन्धमाल्य शोभे भगवती हरिवल्लभे मनुके त्रिभुवन भूतिकर प्रसीद मह्यं। दिग्गस्तिभि कनककुम्भ मुखावशिष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथ ग्रहणीं मृताद्यपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गे तैरपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया। स्तुवन्ते स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अङ्गं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधती वदने मुरारे प्रेमतृपा प्रणिहितानि गतागतानि। मालाद्रसोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनायाः। वावन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति यात्तडिदङ्गनेवा। मातुः समस्तजगतां महनीयमूर्त भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमता किल यत् प्रभावान् माङ्गल्यभारि मधुमाथिनि मन्मथेना। मय्या पतेत्यदेहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः। दद्याद्दया नुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम्। नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टिरायाः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्ठीस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै। पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै। नमोऽस्तु दुग्धोदधिजन्मभूत्यै। नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि। त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसम्पासनाविधिसेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसजिनलये सरोजहस्ते धवतलराङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरप्रसीद मह्यं। दिग्गस्तिभिः कनककुम्भमुखावशिष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकाधिनाथग्रहणीं मृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः। स्तुवन्ते स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमतृपा प्रणिहितानि गतागतानि। मालाद्रसोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनायाः। वावन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेवा। मातुः समस्तजगतां महनीयमूर्त भद्राणि मे दशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमता किल यत् प्रभावान् माङ्गल्यभारि मधुमाथिनि मन्मथेना। मय्या पतेत् देहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दया रुद्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टा पुष्टिं कृषिष्ट मम पुष्करविष्टिरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्ठीस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोः तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरन् सङ्कलयन्तु मान्ये। यत्कटाक्षसम्पासनाविधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसजिनले सरोजहस्ते धवतलराङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुके त्रिभुवन भूतिकरि प्रसीद मह्यं। दिग्गस्तिभि कनककुम्भमुखावशिष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथग्रहणीं मृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गे तैरपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया। स्तुवन्ते स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमतृपा प्रणिहितानि गतागतानि। मालाद्रसोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीकपक्ष्मिनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनायाः। वावन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति यात्तडिदङ्गनेवा। मातुः समस्त जगतां महनीय मूर्त भद्राणि मे दशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमता किल यत् प्रभावान् माङ्गल्यभारि मधुमाथिनि मन्मथेना मय्या पतित देहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। दद्यातया नुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम्। नारायण प्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टिराया। गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्ठीस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसम्पासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसजिनले सरोजहस्ते धवतलराङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुके त्रिभुवनभूतिकरि प्रसीद मह्यं। दिग्गस्तिभि कनककुम्भमुखावशिष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथग्रहणीं मृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया। स्तुवन्ते स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमतृपा प्रणिहितानि गतागतानि। मालाद्रसोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदर सहोदरमिन्दिराया आमीलिताक्षमधिकं। अधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीकपक्ष्मिनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया वावन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति यात्तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्त भद्राणि मे दशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमता किल यथ प्रभावान् माङ्गल्यभारि मधुमाथिनि मन्मथेना मय्या पतितदेहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया दद्यादया नुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टिराया गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्ठीस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरन् मान्ये यत् कटाक्षसम्पासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसजिनले सरोजहस्ते धवतलराङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुके त्रिभुवनभूतिकरि प्रसीद मह्यं दिग्गस्तिभि कनककुम्भमुखावशिष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथग्रहणीं मृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ते स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला। माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः। प्रेमतृपा प्रणिहितानि गता गतानि। मालाद्रसोर्मधुकरीव महोत्पलेया। सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम्। आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्यसीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदर सहोदरमिन्दिरायाः। आमीलिताक्षिमधिगम्य मुदा मुकुन्दम्। आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीकपक्ष्मिनेत्रम्। भूते भवेन्मम भुजङ्गशयाङ्गनायाः। वावन्तरे मधुजिताश्रितकौस्तुभेया। हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला। कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे। धाराधरे स्फुरति यात्तडिदङ्गनेवा। मातुः समस्तजगतां महनीयमूर्त। भद्राणि मे दशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमता किल यत् प्रभावान्। माङ्गल्यभारि मधुमाथिनि मन्मथेना। मय्या पतेत्यदेहमन्थरमीक्षणार्धम्। मन्दालसं च मकरालयकन्यकायाः। दद्याद्दयानुपवनो द्रविणाम्बुधाराम्। अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरम्। नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्रा। दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां। पुष्टिं प्रशिष्ट मम पुष्करविष्टिरायाः। गीर्देवतेति गरुडध्वजसुन्दरीति। शाकम्भरीति शशिशेखरवल्लभेति। षष्ठीस्थितिप्रलयकेलिषु संस्थितायै। तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै। रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै। पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै। नमोऽस्तु दुग्धोदधिजन्मभूत्यै। नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि। साम्राज्यदानविभवानि सरोरुहाक्षि। तद्वन्दनानि दुरिताहरणोद्यतानि। मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसम्पासना विधिसेवकस्य सकलार्थसम्पदः। सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसजिनलये सरोजहस्ते धवतलराङ्कुशगन्धमाल्यशोभे। भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं। दिग्गस्तिभिः कनककुम्भमुखावशिष्टा। स्वरवाहिनी विमलचारुजलप्लुताङ्गीं। प्रातर्नमामि जगतां जननीं शेष। लोकादिनाथ ग्रहणीं मृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गे तैरपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ते स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणादिका गुरुतर भाग्य भागिनो भवन्ति ते भुवि बुधभाविताशया।